ओम वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु ॐ शान्तिः शान्तिः शान्तिः। कृपया मया सह रटन्तु। अल्पाक्षरम् असन्दिग्धम् अल्पाक्षरम् असन्दिग्धम् सारवत् विश्वतो मुखम् सारवत् विश्वतो मुखम् स्तोभम् अनवद्यं च अस्तोभम् अनवद्यं च सूत्रविदो विदुः। सूत्रविदो विदुः। एतानि सूत्र लक्षणानि। एतानि सूत्र षट् लक्षणानि। अल्पाक्षरम् असन्दिग्धं सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यम् इति। किमर्थम् अस्माभिः सूत्रपठनं करणीयम्? व्याकरणं संस्कृतव्याकरणम् एव सूत्रद्वारा पाणिनिमहर्षिणा दत्तानि व्याकरणं सूत्रद्वारा दत्तं पाणिनिमहर्षिणा। अतः सूत्रं किं, सूत्रलक्षणानि किं, पाणिनिसूत्रपठनपूर्वं सूत्रं किम् इति ज्ञानम् आवश्यकम्। पाणिनि इति संस्कृतव्याकरणे पाणिनेः नाम अतिप्रसिद्धम्। व्याकरणशास्त्रं किं नाम व्याकरणं? प्रथमं तत् पृच्छामि। किं नाम व्याकरणं? व्याकरणम् इति किम्? व्याकरणम् इत्युक्ते शास्त्रं, येन शास्त्रेण साधवः शब्दाः ज्ञाप्यन्ते तत् शास्त्रं व्याकरणम् इति। संस्कृतव्याकरणे पाणिनिमहर्षिणा रचितम् अष्टाध्यायी नाम ग्रन्थः अतिप्रसिद्धः। तेन एव रचितः अष्टाध्यायी। तदेव अद्यत्वे प्रमाणम् अस्ति।
पाणिनेः प्राक् वैयाकरणाः आसन्, किन्तु पाणिनि महर्षेः नाम अतिप्रसिद्धम्। पाणिनेः प्राक् आपिशलिः, काश्यपः, गार्ग्यः, गालवः, भारद्वाजः, शाकटायनः, शाकल्यः, स्फोटायनः इति अनेक वैयाकरणाः आसन्। एतेषां नाम श्रूयते, किन्तु पाणिनेः महर्षि तेन रचितं सूत्रपाठम् अतिप्रसिद्धम्। साक्षात् महेश्वरस्य प्रसादात् महर्षिणा 14 सूत्राणि प्राप्तानि। 14 सूत्राणि, तेषाम् एव नागेश्वर सूत्राणि इति नाम्ना ज्ञायते। तदपि वयं रटनं कुर्मः। कृपया रटतु। अयिवुन् ऋलृक् ए ओङ् ऐ औच् हयवरट् लन् ञमङणनं गणनम जभै घढधश् खडधश जबगडदश् जबकढधश खफ चठथ चटतौ अपै शशसर् अल् इति माहेश्वराणि सूत्राणि कंठस्थं कृतम् एतानि सूत्राणि। सम्यक्। एतेन क्रमेण वर्तन्ते, तेन क्रमेण एव कंठस्थं करणीयम्। अयुवन् ऋलृक् एतावदेव। तेषां सूत्राणां साहाय्येन एव अष्टाध्यायी नाम ग्रन्थः रचितः महर्षिणा। भगवान् पाणिनि महर्षि भगवतः एव एतानि सूत्राणि प्राप्तानि। अतः व्याकरणशास्त्रस्य आदिमगुरुः साक्षात् महेश्वरः एव। महेश्वरात् आगतानि एतानि सूत्राणि, तानि एव अष्टाध्यायी इति व्याकरणशास्त्रग्रन्थस्य आधारभूतानि भवन्ति। आधारभूतानि सूत्राणि। पाणिनेः ग्रन्थः अष्टाध्यायी, तेन कृतः ग्रन्थः अष्टाध्यायी नाम इति अतिप्रसिद्धः। तस्य अष्टकम्, अष्टिका, शब्दानुशासनं, मूलसूत्रम् इति अन्यनामानि अपि वर्तन्ते। अष्टाध्यायी इत्युक्ते अष्टानाम् अध्यायानां समाहारः अष्टाध्यायी। 8 अध्यायाः सन्ति। प्रत्येकम् अध्याये 4 पादाः सन्ति। अतः संहत्य कति पादाः सन्ति? 30 पादाः सन्ति अस्मिन् ग्रन्थे। अष्टाध्याय्यां 32 पादाः सन्ति। अस्माभिः पूर्वं एषा प्रार्थना कृता। मुनित्रयं कात्यायनः, वररुचिः, पतञ्जलिः, सूत्रकारः इति। कात्यायनः तस्य एव अन्यनामः वररुचिः। तेन एव वार्तिकानि रचितानि। वार्तिकं वररुचिः
अथवा कात्यायनः तस्य एव नाम कात्यायनः पररुचिः इति पाणिनेः उक्तानां विषये अनुक्तानविषयाणां पूर्णार्थमेव कात्यायनेन कृतं तस्य नाम एव वार्तिकम् इति पाणिनेः सूत्राणां कात्यायनस्य वार्तिकानाम् उपरि विस्तृतं व्याख्यानं कृतं केन पतञ्जलि महर्षिणा अतः सूत्रकारः पाणिनि महर्षिः वार्तिककारः वररुचिः महाभाष्यकारः पतञ्जलि मुनिः ते एव मुनित्रयमिति ज्ञायते। महाभाष्यस्य अपि व्याख्यानम् अस्ति। महाभाष्यप्रदीपः कैयट उपाध्यायः इति कैयटः इति वैयाकरणेन भाष्यार्थस्य अवगमनार्थं महाभाष्यप्रदीपः इति व्याख्यानम् अलिखत्। नागेशभट्टः इति महाराष्ट्रस्य जनपदस्य निवासी नागेशभट्टः तेन अपि भाष्यप्रदीप्तोद्योतः इति महाभाष्यार्थस्य अवगमनार्थं व्याख्यानं लिखितम्। अतः व्याकरणविषये बहवः प्राचीन आचार्याः आसन्। व्याकरण ज्ञानार्थं तेषां साहाय्यम् अति आवश्यकम् अस्ति। पाणिनि महर्षिणा कृतम् अष्टाध्यायी अस्ति, किन्तु कथं पठनीयम् अष्टाध्यायी? सूत्रं 4,000 सूत्राणि सन्ति, कथं पठनीयं? कथं नियमः अस्ति, प्रक्रिया अस्ति? तदर्थमेव भट्टोजि दीक्षितस्य वैयाकरणसिद्धान्तकौमुदी इति प्रक्रिया ग्रन्थः अति प्रसिद्धः। तेन रचितः ग्रन्थः तस्य नाम वैयाकरणसिद्धान्तकौमुदी। अत्यन्तं प्रसिद्धः प्रक्रिया ग्रन्थः भट्टोजि दीक्षितः। सः सिद्धान्तकौमुद्यां तस्मिन् ग्रन्थे सर्वाणि अष्टाध्याये विद्यमानानि सूत्राणि व्याख्यातानि, किन्तु सर्वाणि सूत्राणि तेषां पठनं कष्टं भवति। अतः वरदराजभट्टाचार्यः इति अन्यवैयाकरणः अपि आसन्। तेन एव रचितं लघुसिद्धान्तकौमुदी। अष्टाध्याय्यां विद्यमानानि सूत्राणि सर्वाणि सूत्राणि सिद्धान्तकौमुद्यां व्याख्यातानि, किन्तु तत्र प्रसिद्धानि सूत्राणि संगृह्य 1275 सूत्राणि संगृह्य वरदराजभट्टाचार्येण लघुसिद्धान्तकौमुदी रचिता। तद्ग्रन्थः एव वयम् इदानीं पठामः, लघुसिद्धान्तकौमुदी। तत्पूर्वं मागेश्वरसूत्राणि विषये चर्चा करणीया। प्रथमं मागेश्वरसूत्रज्ञानान्तरं लघुसिद्धान्तकौमुदी
लघुसिद्धान्तकौमुद्यां वर्तमानानां सूत्राणां पठनं कुर्मः। प्रथमं प्रकरणमस्ति संहिताप्रकरणं, सन्धिप्रकरणं। तस्य चर्चां कुर्मः। सूत्रपठनान्तरं कुर्मः। तदेव अस्माकं पठनक्रमः। प्रथमं नागेश्वरसूत्राणां कण्ठस्थम् अवश्यं करणीयं। यथा क्रमेण वर्तन्ते अत्र वर्णाः, तेन क्रमेण एव कण्ठस्थं करणीयम्। ऐ उन् ऋलृक् ए ओम् ऐ औच् ऐ अवरट् लन् इति। अस्माभिः पूर्वकक्षायाम् एतेषां विषये चर्चा कृता। नागेश्वरसूत्राणि 14 सूत्राणि, तेन कथं प्रत्याहारनिर्माणं करणीयम् इति पूर्वं दृष्टं वा? अस्माभिः दृष्टमेव। कथं प्रत्याहार इत्युक्ते किम्? प्रत्याहारः इत्युक्ते किम्? अन्तिम अक्षरं महोदय। प्रत्याहारम् इत्युक्ते न अन्तिम अक्षरं। प्रत्याहारम् इत्युक्ते वर्णानां समूहः प्रत्याहारः। कथं वर्णसमूहं करणीयं नियमः अस्ति। यथा अत्र ऐ उन् अस्ति। अकारात् आरभ्य अन्तिमवर्णः अस्ति किल, नकारः। तस्य नाम किम्? तस्य प्रत्ययः इत् संज्ञा अस्ति। तस्य संज्ञा अस्ति इत्। अकारात् आरभ्य नकारात् पर्यन्तं एते वर्णाः सन्ति। अ इ उ। तस्य संक्षेपरूपेण अण् इति प्रत्याहार नाम्ना ज्ञायते। अण् इति युक्ते अकारः, इकारः, उकारः, तेषां वर्णानां गणनं भवति अण् इति युक्ते। प्रत्याहारः इति युक्ते प्रत्याह्रियन्ते संक्षिप्यन्ते वर्णाः अस्मिन् इति प्रत्याहारः। ग्रूपिंग ऑफ लेटर्स, इट इज कॉल्ड प्रत्याहार। अल्पैः अक्षरैः अधिक अक्षराणां बोधः येन भवति सः प्रत्याहारः। प्रत्याहारस्य अर्थः संक्षेपकथनं। You understand what is pratyahara? Pratyahara is grouping of letters. First, before we enter into the Vyakarana Shastram, as I told, Laghu Siddhanta Kaumudi is the text we are going to see, and that too only few topics, not all the topics. Panini Sutram, Sutrapata is the Mula Grantha. Mula Grantha has got Vartika, on which Mahabhashyakara Patanjali has written Mahabhashya. To read that, it is not easy, difficult. Therefore, Bhattoji Dikshita, the famous Vyakarana, he wrote Siddhanta Kaumudi. He covered all the sutras of the Ashtadhyayi, and he has done the Vyakyanam on that. Each sutra he has explained. He classified that sutras, 4,000 sutras, into different prakaranam, and he has elaborated in his work called Siddhanta Kaumudi. Siddhanta Kaumudi therefore covers all the sutras of the Ashtadhyayi, all the 4,000 sutras. Now, can we read the Siddhanta Kaumudi? No, neither we have time nor we have that much knowledge to read. Difficult. Therefore, Vardar Rajacharya, he wrote Laghu Siddhanta Kaumudi, where he had covered 1,200, approximately 1,300 sutras only he has taken and presented. So Laghu Siddhanta, that is only for the Balakas, for the students who are entering into the language. First time for them only Laghu Siddhanta Kaumudi. To study Laghu Siddhanta Kaumudi, we need to know first Mageshwara Sutrani. First we have to understand Mageshwara Sutrani, then only we can enter into the text Laghu Siddhanta Kaumudi.
Either we enter into Lagu Siddhanta Kaumudi and go by the sutra order given in the text, or we are going to take only selected topics like Sandhi topic, Karaka topic, then Stri Pratyaya topic. That is whatever it is there in your syllabus. Sandhi is there in your syllabus. That is the topic we are going to cover. When after completely knowing what this Mageshwara Sutrani, because this Mageshwara Sutrani is the Adhara Bhuta. It is the Adhara for the entire Ashtadhyayi. So to study Ashtadhyayi, to study Lagu Siddhanta Kaumudi, we have to know what is Mageshwara Sutra. Mageshwara Sutra is nothing but the presentation of the letters of the language, the Varnas, letters of the language. How it presents? It presents in a different order, not in the order as it is in the language. The vowels, if you see that, maybe the vowels also, it is not in the order. Is it in the order? Same as in the language? No. No. A is not there, but A is also understood. When you say A is also understood. Why? Because there is no difference between A and A, except only Matra. Right? Only in Matra there is Veda. So A is Ucharitam from the Kanta. So therefore A stands for A, even for Pluta also, 3 Matra also it stands for. So you can bring all its forms. So A, I, U, R, L, A, I, O, O. That is what the order in the language. But here the order is different. A, I, U, R, L, then A, O, then I, O. After that, consonant starts. Consonants, from where it starts? Ha, it starts. I have heard. Not ka, ka, ga, ga. Doesn't start like that. Therefore, there is a complete different order here. This is the order which Lord Shiva revealed to Pandya Maharishi. So this Chaturdasha Sutrani becomes Adhara Bhutani Sutrani for the Ashtadhyayi. Therefore, we need to memorize these 14 sutras as given here, the same order. There should not be any flip of the sutras or the letters within the sutra. I1 means I1, not A, U, E. Cannot be done. So, therefore, Mageshwarat Agatani Sutani Mageshwara Sutrani Tena Pratyahara Nirmanam Bhavati. Is it clear? So, Pratyahara iti yukte Sankshepa Katanam, short representation of a group of letters. That is why I said I translate it as grouping of letters. Right? Grouping of letters. So now we are going to form Pratyaharas. Pratyaharasya Nirmanam Kurmaha. Katam Nirmanam Kurmaha. Pratyaharasya Pratama Varnaha Sutreshu Kutah api Grahitum Shakyate. Sutreshu Kutah api Pratama Varnaha Grahitum Shakyate. Yata A Pratama Varnaha. Antima Varnaha tu it eva bhavitavyam. An ityukte akarat arabhya nakara paryantam. An ityukte an is an pratyaharaha. Tasya pratyaharasya a I U etesham gananam bhavati. Tadvateva ak ityukte kim? Ak iti anya pratyaharasya nama. Tasmin pratyahare ke varnaha santi. Ak. Vadatu. What are the letters in the pratyahara? Ak. Pratyahara you created now. Pratyahara you created. How you created? Starting from the letter. You take the letter A. Any letter you can start. And that pratyahara should end with what letter? It letter. That is a rule. Start from any letter and it must end with the following any it letter, any following it letter. You should not go back. You should only following any it letter. So I take akara
and as a first letter and take the ith letter kakara. So ak. Now ak is a pratyahara, right? So the letters are a, I, u, r, l. Exactly. A, I, u, r. A iti yukte आकारः आकारस्य अपि ग्रहणं भवति अस्तु महोदय दीर्घस्य अपि ग्रहणं भवति इकारस्य ईकारः दीर्घवर्णः किल तस्यापि ग्रहणं भवति उकारस्य अपि ऋकारस्य अपि लकारस्य दीर्घवर्णः अस्ति किल अस्ति वा लकारस्य दीर्घवर्णः अस्ति किं नास्ति केवलं लकारः ह्रस्वः एव दीर्घ लकारः नास्ति संस्कृतभाषायाम् अनन्तरम् इदानीं वदतु एकं प्रत्याहारनिर्माणं कृत्वा के वर्णाः सन्ति इति पश्यामः सर्वस्वराणाम् एकस्मिन् प्रत्याहारे वक्तुं शक्यते आम् अच् अच् सम्यक् अकारात् आरभ्य अकारः प्रथमवर्णः कुतः अपि आरब्धुं शक्यते अकारः प्रथमवर्णः चकारः इत् वर्णः इत् इत्युक्ते संज्ञा अन्तिम व्यञ्जनानां रक्तवर्णे अस्ति किल तेषां संज्ञा इत् भवति अच् इति युक्ते अ इ उ ऋ लृ ए ओ ऐ औ इत् संज्ञकानां वर्णानां गणनं भवति किं न तेषां विहाय अन्येषां वर्णानां गणनं भवति अच् इति युक्ते सर्व स्वराणां गणनं भवति संस्कृतभाषायां वर्तमानानां स्वराणां गणनम् अच् इति स्वराः इति अतः एव स्वराः इति अन्यनाम अच् एतावत् एव करणीयम् इदानीं भवत्यः जानन्ति एव संयुक्त अक्षराणि इति किं संयुक्त द्वयस्य मेलनं वर्णद्वयस्य मेलनम् अवर्ण उच्चारण स्थानस्य मेलनं भवति तेषाम् उच्चारणस्थानं प्रथम उच्चारणस्थानम् अस्ति अन्तिम उच्चारणस्थानम् अस्ति तेषां द्वि उच्चारणस्थानम् अस्ति एकस्थानात् उच्चारणम् आरभ्य अन्यस्थाने तस्य समाप्तं भवति किल संयुक्त अक्षराणि इदानीं वदतु संयुक्तव्यञ्जनानां प्रत्याहार कथं करणीयम् किं महोदय पुनः उच्यतां संयुक्त अक्षराणां स्वराणां प्रत्याहारः किं प्रत्याहारः कः संयुक्त अक्षराणां स्वराणां प्रत्याहारस्य नाम न जाने महोदय इदानीमेव प्रथमवारं शृणोमि अस्मिन् विषये संयुक्त अक्षराणि जानन्ति किम् आम् के तानि कानि न संयुक्त स्वराः अक्षराणि संयुक्त अक्षराणि इत्युक्ते ए ऐ ओ औ तेषां नाम एव संयुक्त अक्षराणि न जानन्ति किम् दीर्घस्वराणां विषये वदति वा भवान् दीर्घस्वराणां विषये वदति वा महोदय भवान् न ते दीर्घाः अपि किन्तु संयुक्त अक्षराणि अपि संयुक्त अक्षराणि चेत् कंजाइंट लेटर्स इति न वा कंजंक्ट वोवेल्स
संयुक्त व्यञ्जनानि conjunct consonants. Don't confuse, okay? अस्तु I'm asking conjunct vowels, not conjunct consonants. मिश्र स्वराणि, संयुक्त स्वराणि, संयुक्त स्वराः, संयुक्त अक्षराणि, ए ऐ ओ औ. एकारस्य उच्चारणस्थानं किं? कण्ठात् आरभ्य तालुपर्यन्तं. कण्ठात् आरभ्य तालु तस्य समाप्तिः भवति. ए दैतोः कण्ठतालु. I think first you have to know about these swara, the ucharanam sthanam of the swara, etc. It's very important. You have not studied all these things at ucharanam. Hello? आं महोदय न ज्ञातम् अस्माभिः. That is very important to know first, actually. See, okay. Let me explain that, because that is all very important. Before then only you will understand what is we say, what we talk about. Okay. Idanim वदामि संयुक्त अक्षराणि सर्वाणि. पश्यतु. अक्षरम् अक्षरमिति इत्युक्ते किं? तस्य क्षरः न भवति, तदेव अक्षरं किल? अक्षरं पश्यति किं मम PDF? आं दृश्यते महोदय. अक्षरं श्रवणेन्द्रियग्राह्यम् अक्षरम्. अक्षरम् इत्युक्ते श्रवणेन्द्रिय इत्युक्ते श्रोत्रेन्द्रियग्राह्यम् अक्षरं. न क्षरति इति अक्षरं, तस्य विनाशः न भवति, तदेव अक्षरम् इति. तच्च कण्ठतालु कण्ठताल्वादि ताल्वाद्यभिघातेन अभिव्यज्यते. It means it is expressed from the kantatalu etc. That is from the place of pronunciation. Abhivyajyate, it is manifest from the vocal organs kantatalu etc. Aksharasya eva namantaram varnaha iti. Samskrita aksharani navapanchashat. Swaraha dvavimshatihi. Kati swaraha santi? Dvavimshatihi. 22. प्लुताः, ह्रस्वाः दीर्घाः प्लुताः. अकारः आकारः प्लुत अकारः. अ इ उ ऋ ल. अकारस्य दीर्घाः प्लुताः स्तः. तद्वदेव इकारः उकारस्य, किन्तु लकारस्य दीर्घः नास्ति, किन्तु प्लुतः अस्ति. अनन्तरं अस्ति संयुक्त अक्षराणि ए ऐ ओ औ. ते एव संयुक्त अक्षराणि, तेषाम् एव नाम एव संयुक्त अक्षराणि. Conjunct vowels. Why it is called conjunct vowels? You can see here. I think it is given here. Let me explain that. Sanyukta Vyanjanani. It is not there. Let me explain. Okay, here it is not there, but let me explain that. Just a minute. Sanyukta Vyanjanani. अत्र पश्यतु मम PowerPoint. Simple vowels. Do you see the PowerPoint? आं महोदय दृश्यते. Simple vowels. Samanasvaraha. Samanasvaraha इत्युक्ते simple vowels. Amishra-swaraha. A, I, U, R इति. R, L इति
इति अमिश्रस्वराः। कति अमिश्रस्वराः? कति सन्ति? नव अमिश्रस्वराः, समानस्वराः। इदानीं पश्यतु, संयुक्तस्वराः। संयुक्तस्वराः इत्युक्ते डिफ्थांग्स् इन् इंग्लिश आर् कंजंक्ट वर्बल्स्। ए ऐ ओ औ, तेषां नाम एव संयुक्तस्वराः अथवा संयुक्त अक्षराणि। मिश्रस्वराः ए ऐ ओ औ। किमर्थं तस्य नाम, तेषां नाम मिश्रस्वराः, संयुक्तस्वराः अथवा संयुक्त अक्षराणि? In English, why it is called the conjunct vowels or diphthongs? Because you see, simple vowels have the same sound at the beginning, at the end, whereas diphthongs is the sanyukta aksharani. The diphthongs are formed by the combination of two vowels in a syllable. It begins with the sound of one vowel and ends with the sound of another vowel. For example, A starts, the letter A, Ucharanam of A, it starts from the throat, and it ends with the talu. Talu is palate. The starting from the A, ending with the palate, the sound is A and E. The combination of two vowels, that is called conjunct vowels. So, the pronunciation of that vowel starts with one place and ends with another place. Those vowels are called Sanyukta Aksharani. Avagachanti kim? आं महोदय, इदानीं स्पष्टमस्ति। प्रथमवारं इदानीमेव जानामि। It's very important. All these things are basics. So, therefore, okay. So, conjunct vowels. Conjunct consonants are different. That we know. That you know it very well. Now we are talking about conjunct vowels. Okay. Now, idanim pashyatu conjunct vowels. Idanim vadatu. Conjunct vowels. Conjunct vowels. Sanyukta aksharani. H प्रत्ययः। H प्रत्ययः. H एव संयुक्त अक्षराणां प्रत्याहारस्य संयुक्त अक्षराणां प्रत्याहारः। H एव। H इत्युक्ते A O I औ। A O I औ। अवगच्छन्ति किम्? आं महोदय। आं महोदय, स्पष्टमस्ति इदानीं। अक् अच् इत्युक्ते सर्वे स्वराः। अक् इत्युक्ते किम्? अक् सिम्पल् वर्बल्स्। पश्यतु, अत्र पूर्वं न दृष्टमेव। अक् इत्युक्ते सर्वे आ इ उ ऋ लृ सर्वे अमिश्रस्वराः, सिम्पल् वर्बल्स्। तेषां गणनं भवति अक् इत्युक्ते। एच् इत्युक्ते संयुक्तस्वराणां गणनं भवति। अच् इत्युक्ते सर्वे स्वराणां गणनं भवति। अवगच्छति? आं महोदय। अक् अच् एच् इति। अनन्तरं पश्यतु, हयवरट् अस्ति, हयवरट् लन् न्यामङणनम्। अत्र पश्यतु, सूत्रे हकारः ऊष्मवर्णः, अकारः, तं विहाय या वर ल अस्ति। अत्र या वर ल, तेषां नाम किम्? अन्तस्थवर्णाः किल? आं महोदय। तस्य प्रत्याहारः कथं भवति? हट् इति वा? न, यन् इति। हकारं विहाय या वर ल अन्तस्थवर्णाः। ओ आम् आम्, अवगच्छामि। यन् इति भवति प्रत्याहारः। यन् प्रत्याहारे सर्वे अन्तस्थ वर्णानां गणनं भवति। पश्यतु, अत्र सप्तम
सूत्रं ञ कति वर्णाः सन्ति अत्र इत् संज्ञकवर्णं विहाय कति वर्णाः सन्ति कुत्र महोदय सप्त सूत्रे सप्तमसूत्रे कति वर्णाः सन्ति पंच वर्णाः सन्ति किल आम् ञ आम् ते प्रत्येकं वर्गस्य पञ्चमवर्णाः आम् अनुनासिकस्वराः अनुनासिका सर्वे अनुनासिकानाम् इदानीं प्रत्याहारः भवति कथं भवति किं भवति ञम् इति भवति आम् ज्ञम् कारात् आरभ्य मकारात् पर्यन्तं ये वर्णाः सन्ति अनुनासिक वर्णाः सन्ति वर्गीय पंचमवर्णाः सन्ति तेषां गणनं भवति तस्य प्रत्याहारस्य नाम ञम् अवगच्छन्ति आम् तद्वदेव पश्यतु अष्टम तथा नवमसूत्रे के वर्णाः सन्ति झमै गडदश् के वर्णाः सन्ति अत्र वदतु चतुर्थवर्णाः सर्ववर्गाणां चतुर्थवर्णाः सन्ति किल झ भ घ ढ ध आम् आम् महोदय अष्टम तथा नवम सूत्रं तेषाम् अष्टम तथा नवम सूत्र अष्टमसूत्रस्य प्रथमवर्णः जकारः नवमसूत्रस्य अन्तिम इत् संज्ञकवर्णः शकारः अतः झष् इति प्रत्याहारे वर्गचतुर्थ वर्णानां गणनं भवति ख ख घ घ घ अस्ति किल घकारः अस्ति तद्वदेव झकारः अस्ति धकारः अस्ति धकारः अस्ति भकारः अस्ति वर्ग चतुर्थ वर्णानां समाहारः अस्ति झष् इति प्रत्याहारे अवगच्छन्ति अवगतं महोदय सम्यक् तद्वदेव दशमसूत्रे किमस्ति केषां वर्णानां गणनम् अस्ति तृतीय वर्गाणां न तृतीय सर्ववर्गाणां तृतीय सर्ववर्गाणां तृतीय अक्षराणि सन्ति तृतीय व्यञ्जनम् आम् ज ब ग ड द सर्ववर्गाणां तृतीयवर्णः अस्ति किल ज ब ग ड द तेषां गणनं भवति तस्य प्रत्याहारस्य निर्माणं कथं भवति तस्य नाम किं प्रत्याहारस्य नाम झष् भवति झष् इत्युक्ते सर्ववर्गाणां तृतीय अक्षराणि तृतीय व्यञ्जनानि आम् अत्र पश्यतु 11 तथा 12 सूत्रं तत्तु द्वितीय प्रथम सम्यक् भवति द्वितीय तथा प्रथमवर्णानां द्वितीय तथा प्रथम सर्ववर्गाणां प्रथम तथा द्वितीय व्यञ्जनानां गणनं भवति ख द्वितीयवर्णः किल प्रथमवर्गस्य द्वितीयवर्णः ख पंचमवर्गस्य द्वितीयवर्णः छ द्वितीयवर्गस्य द्वितीयवर्णः ठ तृतीयवर्गस्य द्वितीयवर्णः थ चतुर्थवर्गस्य द्वितीयवर्णः सर्वे द्वितीयवर्णाः सन्ति च ट त क प वर्ग सर्ववर्ग प्रथमवर्णाः अतः तस्य प्रत्याहार कथं भवति प्रत्याहार निर्माणं खै भवति खै इत्युक्ते वर्ग प्रथम तथा द्वितीय वर्णानां गणनं भवति खै इत्युक्ते व्यञ्जनानां गणनं तद्वदेव इदानीं पश्यतु 13 तथा 14 सूत्रे के वर्णाः सन्ति तेषां प्रत्याहार
कथं भवति प्रत्याहारनिर्माणं कथं भवति कल् इति शल् इति त्रयोदश तथा चतुर्दश खल् शल् शल् इति युक्ते श श स ह सर्व ऊष्म वर्णानां गणनं भवति शल् प्रत्याहारे किल आं महोदय एतावदेव करणीयम् इदानीं वदतु कथं सर्वव्यञ्जनानां गणनं करणीयं प्रत्याहारद्वारा हल् हल् कुत्र अस्ति हकार ह अयवर तत्र प्रथमवर्गः अनन्तरं हल् मध्ये अन्तिमसूत्रस्य अन्तिमवर्णः मिलित्वा हल् इति व्यञ्जनाक्षराणां प्रत्ययः सम्यक् भवति अन्तस्थ स्वरः अन्तस्थवर्णः अपि दृष्टं यन् इति प्रत्याहारः दृष्टम् इदानीं एतत् वदतु अस्मिन् सूत्रे अस्माभिः प्रथम द्वितीय तथा तृतीय तथा चतुर्थ सूत्रद्वारा सर्वेषां सर्वस्वराणां गणनं कृतम् अनन्तरं पञ्चमसूत्रादारभ्य चतुर्दशसूत्रपर्यन्तं सर्वव्यञ्जनानां गणनं भवति तस्मिन् इदानीं के मृदुव्यञ्जनानि के कठोरव्यञ्जनानि तेषां प्रत्याहारनिर्माणं कथं भवति वदतु प्रथमं जानन्ति किं मृदुव्यञ्जनानि कानि कठोरव्यञ्जनानि तृतीय चतुर्थ सम्यक् तृतीय चतुर्थ व्यञ्जनानां संयोजनं केवलं तृतीय चतुर्थ पञ्चम ऊष्मवर्णानां गणनं न भवति ऊष्मवर्ण एते त्रयः वर्णाः कठोरव्यञ्जनानि ओ अस्तु महोदय हकारः अस्ति किल ऊष्मवर्णे हकारः सः सः मृदुव्यञ्जनं भवति हकारः तदर्थम् एव हयवरट् तदर्थमेव हकारः ऊष्मवर्णेन सह अत्र अस्ति हकारः मृदुव्यञ्जनं किन्तु ऊष्मवर्णानां प्रथम द्वितीय तथा तृतीयवर्णः श स ते कठोरव्यञ्जनानि ते सर्वे तर्हि मृदुव्यञ्जनानां प्रत्ययः तु हश् इति भवति सम्यक् भवति पञ्चमसूत्रात् आरभ्य अकारात् आरभ्य दशमसूत्रे शकारः इत्संज्ञकः शकारः अस्ति किल तत्पर्यन्तं हश् इति प्रत्याहारे सर्व मृदुव्यञ्जनानां गणनं भवति अस्तु महोदय बहु स्पष्टमस्ति अतः एव मृदुव्यञ्जनानाम् अन्यनाम हश् मृदुव्यञ्जनानाम् अन्यनाम संक्षेपनाम हश् भवति तद्वदेव वदतु इदानीं कठोरव्यञ्जनानां प्रत्याहारः संक्षेपकथनं कथं भवति शर् इति युक्ते केवलं ऊष्मवर्णाः एव कठोरव्यञ्जनानि किम् तर्हि कर्कश अपि कठोरव्यञ्जन मध्ये न भवति वा महोदय प्रथम तथा द्वितीयवर्णः व्यञ्जनानि अपि कठोरव्यञ्जनानि एव किल तर्हि खर् भवति सम्यक् खर् भवति खर् इति युक्ते सर्वे सर्वकठोरव्यञ्जनानां समूहः खर् इति कठोरव्यञ्जनानि नाम तु कठोरव्यञ्जनानां कति अक्षराणि सन्ति कठोरव्यञ्जनानि बिग् नेम् तस्य संक्षेपरूपेण खर् इति वक्तुं शक्यते अवगच्छन्ति
तद्वतेव मृदुव्यञ्जनानि तस्यापि हश् इति संक्षेपरूपेण वक्तुं शक्यते। तदेव इदानीम् अत्र दत्तं मया पश्यतु एकं द्रक्ष्यामि तत् इदानीम् अत्र पश्यतु एकनिमिषम् अत्र पश्यतु let us do some practice of forming pratyaharas. You have to remember the Magesha Sutra. An iti yukte a ivu, ik iti yukte ivu rl, uk is url, ak is a I U R L. It covers all the simple vowels, right? You know what simple vowels now? Am Mahodaya. Amishra Swaraha. And yang is A O. What about H? H covers Mishra Swaraha. Mishra Swara. Sarve Sanyukta अथवा Mishra Swaraha. Ach iti yukte sarve sarva अक्षराणां समूहः आ इ उ र ल ए ओ ऐ औ. Ach covers all the vowels, right? सर्व स्वराक्षराणां संयोगः समूहः अच् इति युक्ते. अतः एव स्वराः इति अन्य नाम अच्, संक्षेप नाम अच्. अट् इति युक्ते सर्व कठोर न अट् अट् इति युक्ते स्वराणां तथा ऊष्मवर्णानां ऊष्म मृदुव्यञ्जनं तथा अन्तस्थ स्वराणां प्रथम ह्यवर इति तृतीय त्रयः वर्णः तेषां समूहः भवति. द्वयोः कः सम्बन्धः अस्ति महोदय? स्वराक्षराणाम् अन्तस्थानां कः सम्बन्धः अस्ति? कोऽपि सम्बन्धः नास्ति. अट् इति प्रत्याहार निर्माणं कर्तुं शक्यते. अस्तु अस्तु कोऽपि सम्बन्धः नास्ति. अट् इति प्रत्याहारं भवितुं शक्यते किल? आम् आरभ्य टकारात् पर्यन्तं तस्मिन् के वर्णाः सन्ति सर्व स्वराणां तथा हकारः ऊष्मवर्णः अस्ति, यकारः अस्ति, वकारः अस्ति, रेप अपि अस्ति. अस्तु अस्तु महोदय, इदानीं स्पष्टम्. यन् इति युक्ते यन् प्रत्याहारे के वर्णाः सन्ति? य र ल व. य व र ल. एतावदेव वक्तव्यं. यथा दत्तं सूत्रे तद्वदेव तत्क्रमेण एव वक्तव्यं. य व र ल. य व र ल. इदानीं पश्यतु अत्र मागेशसूत्रमेव दत्तमत्र, किन्तु मया अत्र दत्तं सुलभप्रक्रिया सुलभरूपेण दत्तं. पश्यतु, अयुवन् ऋलुक् अयुवन् प्रथमसूत्रमस्ति, द्वितीयसूत्रं ऋलुक् अस्ति. प्रथम द्वितीय सूत्रे सर्व अमिश्रस्वराणां समूहः अस्ति. Simple vowels. All simple vowels are covered in the first two sutras, right? Similarly, तृतीय तथा चतुर्थ सूत्रे सर्व संयुक्त स्वराणां समूहः अस्ति. All conjunct vowels are covered in the third and the fourth sutra. So you see how I have written the sutra. I have written the sutra in the same order. I have not done any change. Ayuvan riluk. Evom I out. I just put the sutra, second sutra in the same line. I'm putting the same line. I'm showing here all simple vowels are covered in the first two sutras, and all conjunct vowels are covered in the next two sutras. That is Evom I out. H iti yukte H pratyahare संयुक्त व्यंजनानां गणनं भवति. अक् इति युक्ते सर्व अमिश्रस्वराणां गणनं भवति. तद्वदेव हयवरट् लन्. अत्र किमस्ति? हकारः अस्ति,
तत्तु ऊष्मवर्णः अनन्तरं सर्व अन्तस्थ वर्णाः सन्ति all semi vowels are covered अन्तस्थ वर्णाः ज्ञामाङ्गणनं पञ्चमवर्णाः अनुनासिकवर्णाः वर्ग प्रत्येकं वर्गस्य पञ्चमवर्णानां समूहः ज्ञामाङ्गणनं ज्ञम् इति प्रत्याहारे तेषां गणनं भवति all the fifth letters are covered in the pratyahara ज्ञम् in the sutra ज्ञामाङ्गणनं. Then the next sutra jhabai gadadash. I put the two sutras together in the same order. Jabai gadadash, it covers fourth letter of all the classes, and Jaba gadadash covers third letter of all the classes, and the next two sutras Khapa Chathatha Chatatau Kapai covers second and the first letters of all the classes. Then the last two sutras Shasha Sar and Hal, it covers all the sibilants. If you can remember this, it's very easy to form the pratyahara and also to know the content of the pratyahara. Do you follow? Is it understandable? आं महोदय बहु स्पष्टमस्ति. You please repeat after me now. Ayun ruluk Eong I ouch एओङ् ऐऔच् Hayavarat lan हयवरट् लण् Nyamangananam ञमाङणनं Jabhai Ghadadash झभञ् गडधश् Jabagadadash जबगडदश् Khapa Chathatha Chatatau Kapai कफ छठत चटतौ कफै Shashasar Hal. शशसर् हल्. Is there any difference between what we saw before and this? Is it not the same thing? Is it different or is it is same? Same thing, right? Yes. The first two sutras I have written in one line, and I have showed these two sutras cover all the simple vowels. The next two sutras, third and fourth sutra, I have put in a single line and showed that these two sutras cover all the conjunct vowels. Then the fourth and fifth and sixth sutra covers hakara, which is a sibilant, and covers all the semi vowels. Seventh sutra covers all the fifth letters of all the classes. Eighth and ninth sutra covers fourth letter of all the classes. 10th sutra covers third letter of all the classes. And 11th and 12th sutra, second and first letter of all the class consonants. And 13th and 15th sutra covers all the sibilants. Very easy to remember. So now you remember like this: the simple vowels, conjunct vowels, ha plus semi vowels, 5, 4, 3, 2, 1 sibilants. This order, if you remember, it will be easy to form the pratyahara or even to know the content of any pratyahara. अस्तु महोदय. 5, 4, 3, 2, 1, you can remember. It's a descending order. Start from simple vowels, then conjunct vowels, then ha and semi vowels, then 5, 4, 3, 2, 1 and sibilants. Now, can you form the pratyahara of, can you write the letters, content of the pratyahara is given here. Etesham pratyaharanam ke varnaha santi iti lekaniyam. Katham shakyate? आं शक्यते. गृहपाठः वा इदानीं करणीयः? This you can take it as your assignment. That is what your madam also asked me to give you assignment. This you can take it as your assignment. You just write a small assignment mentioning a little about Vyakaranam and the Vyakarana Sampradaya, who are all the teachers, the names, whatever I mentioned, the Grantha, and how to begin the Vyakarana study. That is with this Mageshwara, Introduction to Mageshwara Sutrani. And Mageshwara Sutra, these 41 sutra, 41 pratyaharas, I think maybe 41 or maybe 40. What are all the the letters are covered by this pratyahara that you can write. This is, you can take it as an assignment. You can write in English or you can write in Sanskritam, your choice. You can take this as your assignment and you can give. Okay. Before when should we submit this assignment? When do you want? Whenever you take your time, not too much time. Okay, take 1 week, no problem. Right? Is it difficult?
Is it difficult or? No, it's easy, Mahodaya. You don't have to write a lot very in what do you call it, stories. Just write very simple. Okay. What is किं नाम व्याकरणं? व्याकरण प्राचीन आचार्याः के तेषां रचितानि पुस्तकानि अथवा ग्रन्थस्य नाम किमर्थं पाणिनि अष्टाध्यायी व्याकरणं पठनीयं, तस्य ग्रन्थस्य नाम किं, पाणिनीय महर्षेः तस्य अष्टाध्यायी पठनपूर्वं मागेशसूत्रस्य परिचयम् आवश्यकम्, and मागेशसूत्राणि कानि, तेषां तेन कथं प्रत्याहारनिर्माणं करणीयम् इति वक्तव्यं. तद्वदेव असैन्मेण्ट्. अस्तु महोदय, स्पष्टम्. Okay, so now here let us take some example. Both of you can answer. Other two students are absent. You please inform them. Let them do also. Now, let me ask you very simple. Char ityukte के वर्णाः सन्ति चर् प्रत्याहारे? Char. I'll tell you simple. Please follow me. This is very, I'll tell you easy way to form. Now, see, in the Mageshwara Sutra, please note this. The Yitta letters you have to remember. There is no other choice. The Yitta letters of each Sutra, you need to remember. Like Ayivun, Nakara is first Yitta letter. And Rilik, Kakara, Nakara, Chakara, these Yitta letters, you have to memorize this Mageshwara Sutra. There is no choice. So which Sutra has got which Yitta letter, you have to know. Now, as I told you, the order of the Sutra, simple vowels, conjunct vowels, Ha and Ushma Varna, sorry, semi vowels. Then this simple vowels, conjunct vowels, then Ha, Ushma, then Antasasaraha, then 5, 4, 3, 2, 1, and Ushma Varna I said. That order you remember. Now you take any one thing. Suppose if I take Ash. Do you see my cursor? Ash. What is the first letter? Ayivu. Ayivu. Kutra asti akaraha? Akaraha समासूत्रे अस्ति. Akaraha amishya swaraha kila. Simple vowel. Yes. So start from simple vowel. No, shakaraha kutra asti? Shakara itsanyaka varnaha kutra asti? गडदश मध्ये अस्ति. जबगडदश अस्ति किल? ओ जबगडदश. आं महोदय. जबगडदश के ते के जबगडदश मृदुव्यञ्जनानि ते के जबगडदश. Third letter of all the class consonants, right? Now A is simple vowels. Now you take that table. Start from simple vowels. Simple vowels, then conjunct vowels, Ha plus semi vowels, 5, 4, 3. Stop there. All the letters are covered? Yes. So start from A and covers from A up to Shakara. What are the letters inside? All the simple vowels, conjunct vowels, Ha and semi vowels, 5, 4, 3. Just you have to write it simple, right? All these letters are covered in the Pratyahara Hash. Similarly, now you tell the letters of the Pratyahara Yar. Yar ityukte tasmin pratyahare ke varnaha santi? Yar madhye yakaraha ityukte antastha मध्ये आगच्छति. antastha varnaha antastha किल? antastha kutra asti? Simple vowels, conjunct vowels, Ha plus antastha. Antastha repa kutra asti? Shashasar ityukte te ushmavarnaha. Ushmavarnaha kutra asti? Simple vowels,
conjunct vowels, then ha semi vowels. There you start. Semi vowels you start where ya is there. Then 5, 4, 3, 2, and Ushva Varna, sibilants. Stop with the repa. Don't include hal. Okay. Repa you have to stop here because repa is 8th letter in the yer. So therefore covers all the semi vowels, 5th letter, 4th letter of all the classes, 3rd letter, 2nd letter, and 1st letter of all the classes, then the first 3 sibilants, right? These are the content of the pratyahara yar. Is it easy to follow? Easy Mahor. Saralamasti. First you have to remember this order. This order once you remember and you memorize the Magesha Sutra, then the Pratyahara Nirmanam or knowing the content of the Pratyahara becomes easy. You have to know the content of the Pratyahara. That is very important. That is what we are going to use in the Sutra. Right? Mahodaya. Any doubt in this, Kausalya ji? You have any doubt? Antastha tasya aparanama eva semi vowels va? Semi vowels, yes. Astu. Ante tishtati. Tasya स्वराः इति वक्तुं न शक्यते. व्यञ्जनमपि इति अपि वक्तुं न शक्यते. तेषां मध्ये सन्ति. अतः एव अन्तस्थस्वराः इति तस्य नाम, अन्तस्थाः इति नाम. अस्तु महोदय. एतावत् कोऽपि सन्देहः नास्ति. Very good. So with this we conclude the Mageshwara Sutra. So Magesha Sutra is concluded. So you please write the pratyahara of this. Write the letters of these pratyaharas. And what is the advantage of pratyahara? It represents a group of letters, and the grouping of letters helps in achieving the alpaksharatvam, important lakshanam of a sutra. So grouping of letters helps us to achieve the alpaksharatvam, which is an important lakshanam, sutra lakshanam. So instead of using the word kathora vyanjanani, a long word, Pani Maharshi can just simply say kar. Instead of saying mridu vyanjanam, mridu vyanjanam, many letters are there. Pani Maharshi can simply say hash. Instead of saying swaraha, he can simply say ach. Similarly, instead of saying antastaha, that is semi vowels, you can say yan. That is the advantage, right? This is called sutra lakshanam. Alpaksharatvam is very, very important. That is why we chant alpaksharam asandigdam saravati vishwatomukam sutra lakshanam. We started with sutra lakshanam and we established how this alpaksharatvam is achieved in pratyahara nirmana, right? So with this Magesha Sutra is completed. Next class we will enter into the topic called Sandhi. But you need to know, have some strong basics. So I would recommend you to go through this document. This is Samskrita Bharati Sandhi file. I have taught all these things very elaborately in my class. Those classes are available online. If you can watch the video, any beginners, I teach them all this very elaborately. But I don't know whether you have time to read this. If you don't have time, I can explain this maybe in one class quickly. Okay. This aksharam is निवेदनम् अस्ति. वदतु. अस्य पूर्वम् एकं PDF शेर् कृतवान् किल, तत् सामग्रीं प्रेषयितुं शक्यते वा? पूर्वमेव प्रेषितवान्. तत्र अस्तु महोदय, अहं सम्यक् अन्वेषणं करोमि. किं PDF अथवा PPT? एतदेव माहेश्वरसूत्राणि, तस्य विवरणं सर्वम्. एतस्य PPT? PDF नो चेत् PPT, किमपि सामग्रीरूपेण पठितुमेव. अहं पूर्वं प्रेषितवान्.
पुनः प्रेषयामि okay so now I leave it to you to whether you want to know all these things in detail. If you want to know in detail, we need to have separate class. Okay, so I can teach you if you want in detail. You can see karkasha vyanjanani kar, mrudi vyanjanani hash. So I can will need to know many things are there actually. All these are basics. I don't know whether you know all these things. What is ayoga vagaha? Do you know what is udatta anudatta nasikaha? All those things? No, Mahodaya. Okay. Actually, this is the first class we are learning these much of basics elaborately. Very good. Okay. So if you do this one, it will take some more time. Maybe we will see. Next class, anyway, I will do Sandhi. Maybe this I will explain once for your general knowledge, not from the examination point of view, because you're all BA Sanskrit students, right? You must know all these things. Yes, we must. These are all basic things you must know. So I'll try to teach you. Okay. So shall we stop here? Idanim samapayamaha. Samapayamah. Shvah milamaha punah. अस्तु महोदय. संशयः अस्ति वा अद्य कक्षायां कोऽपि? किम् अभवत् अन्येषां छात्राणां? तेषां दर्शनं न भवति? ते आगतवत्यौ किन्तु पुनः गतवत्यौ महोदय. कोऽपि क्लेशः नेट्वर्क् समस्या इति मन्ये. सम्यक् अस्ति. पुनः मिलामः श्वः. इदानीं समापयामः. शान्तिपाठ प्रार्थना. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्तिः शान्तिः शान्तिः. हरिः ॐ श्रीगुरुभ्यो नमः. हरिः ॐ. And remember the assignment, just you write in simple lines, simple words, whatever you understood about the Vyakaranam and the systems, whatever the slides which I have sent, based on that you can write and send it. And Mageshwara Sutra, that Pratyahara, you can write. Okay. And this video I will post in, I will post it in the YouTube channel and then forward you. You can go through that again if you have doubts. Right? अस्तु महोदय. धन्यवादः. धन्यवादः. धन्यवादः महोदय. धन्यवादः.